ततः पुनः क्रियाशक्यन्ते सर्वं कार्यभूतं यावदनुत्तरे प्रविश्यति तावत् तावदेव पूर्वं संवेदनसारतया प्रकाशमात्रत्वेन बिन्दुतया आस्ते अम् इति। तो तत्र बिन्दु अनुद्ग्रह इत्यस्य अत्र कश्चित् अपरः अर्थः कृतं। शक्तिरम्ब भवति क्रियामयी तत्तनु बीजयोनिविधि भेदभेदिता मातृका सुकृतमातृलक्षण। अत्र मातृका सुकृतमातृलक्षणा इति बीजयोनिभेदभेदिता अत्र अशेषां समेषामेव मातृकाणां मन्ये कालिदासेन मातृका जातस्य एव अत्र समाहारः कृतं। केवलम् अन्त्य चतुर्थः पञ्चदशमः षोडशः वा स्वरः अत्र नाभिप्रेतम्। किन्तु तथापि शक्तिरम्ब भवति क्रियामयी तत्र मातृका मातृलक्षणा मातृका सुकृतमातृलक्षणा अम् अह इति उभयोरेव अत्र ग्रहणं कृतम्। अस्माकं पक्षे तु सानुस्वारा मातृका विसर्गयुता मातृका एव आहत्य तत्र अनुस्वारे नादात्मतया बीजात्मिका और योन्यात्मिका अनुस्वारे और विसर्गे अंतर्भाव्यन्ते। अतएव अनया युक्त्या अपि आपाततो अकारः दशविसर्गः चतुर्दशमः स्वरः पञ्चदशमः और षोडशः स्वरः अह इति अवशिष्यते। संवेदनसारतया प्रकाशमात्रत्वेन बिन्दुतया आस्ते अम् इति ततस्तदैव अनुत्तरस्य विसर्गो जायते अह इति। तो अनुत्तरे प्रवेशः अनुत्तरस्य विसर्गः ततः तत्रैव अकारा उत्तरवर्ती अहकारः ततः समुत्पद्यते। अस्माकं मते आकाशे आकाशस्य अधिपति सदाशिवः सदाशिवस्य सोमकलाः भवन्ति षोडशकलाः सप्तदश्यां कलायां भवति त्रुटिपातः तदनन्तरं चराचरं लीयते चराचरस्य प्रविलीने सति एव अनुत्तरे प्रवेशः भवति इति अस्माकं व्याख्या। पठ्यतां जी पौवी भट्ट जी। अथाधुना परशक्ति समुत्थ बिन्दुरूपाया अम्बायाः स्वकार्य नादबिन्दुरूप पराभेदेन त्रैविध्ये श्रवण कुचरस्य च बुद्धिलक्षणस्य ज्ञातस्य कारणत्वेन शब्दार्थ उभयात्मक जगन्नियामकत्वं नाद बिंदु बीजानां च पूर्वपूर्वं प्रति उत्तरोत्तरस्य कारणत्वं पूर्वापेक्षया उत्तरोत्तरस्य सूक्ष्मत्वं च आगमोक्तम् अनुवदन् पराम्बां महाकारिकां स्तौति। मुझे स्पष्टं भवति न वा बौद्धि भट्ट जी? नैव स्वामी शरण पूर्वस्मिन् श्लोके युगमके किं किं प्रोक्तम्? छन्दवर्गे एतावता किं प्रोक्तम्? सौरकला 12 षण्ढवर्ज्या स्वराः भवन्ति सूर्यस्य 12 कला ऋरि वर्जिताः। तृतीये भवति आहत्य 16 कलाः भवन्ति चन्द्रमसः कलाः। ताश्च अन्तिमा कला अम्कारः अहकारे सम्पूर्णं तस्मिन् पर्यवस्यते। तदनन्तरम् अनुत्तरे अह विमर्शात्मके यद्वा अह तत्र विसर्गात्मके अनुत्तरे सम्पूर्णं प्रविशति। अस्य अर्थान्तर ऊहे अनुत्तरे प्रविशति इत्यस्य अर्थः भवति सदाशिवे अन्तिमकलायाः अनन्तरं त्रुटिपातेन भवति लीयते सचराचरं। तदनन्तरं परमेश्वरः यथा सर्वज्ञः सर्वकर्ता सर्वज्ञः भवति तत् साधकः अपि भवति। त्रुटिपाते सर्वज्ञ सर्वकर्तृत्वलाभः। त्रुटिपाते तर्हि एवत्र क्रियामयी भवति। क्रियामयी त्वत्तनुर्जयति। क्रियामयी तनुः सर्वकर्तृत्व यस्याः तादृशं परमेश्वरस्य रूपं भवति विलसति। सदा सादा शैवी कलायाः अनन्तरं सादाख्या कलायाः अनन्तरं स्तौति। इदानीं
परशक्तिसमुत्थबिन्दुरूपायाः अम्बायाः परशक्तिः भवति परशक्तिसमुत्थबिन्दुरूपाया अम्बाया स्वकार्यनादबिन्दुबीजरूपपराभेदेन तत्र त्रिधा विभजति नादबिन्दुबीजरूपेण पराभेदस्य परायाः परावाक् एव पराशक्तिरेव त्रिधा स्वात्मानं विभजति श्रवणगोचरस्य च बुद्धिलक्षणस्य नादस्य नादः किम् यत् श्रवणगोचरं बुद्धिलक्षणस्य नादस्य कारणत्वेन शब्दार्थोभयात्मकजगद्नियामकत्वम् शब्दः आर्थी शाब्दी सृष्टिर्भवति आर्थी सृष्टिर्भवति शाब्दी सृष्टिं प्रविष्टाः चित्शक्ति शब्दब्रह्मावच्छिन्न चैतन्याकारा अर्थावच्छिन्न चैतन्याकारा वा तो एतेषां नियामकत्वम् एतेषां जगन्नियामकत्वम् शाब्द्याः सृष्टेर्नियामकत्वम् आर्थ्याः अर्थमय्याः सृष्ट्याः नियामकत्वं नादबिन्दुबीजानां च पूर्वपूर्वं प्रति उत्तरोत्तरस्य कारणत्वम् पूर्वपूर्वापेक्षया उत्तरोत्तरस्य सूक्ष्मत्वं च आगमोक्तम् अनुवदन् अर्थात् बीजस्य बिन्दुः कारणम् अतः बिन्दुः कारणम् अपेक्ष्य सूक्ष्मतरम् नादः बिन्दुकारणम् अतैव नादस्य बिन्दुम् अपेक्ष्य सौक्ष्म्यं सूक्ष्मता एवं नादः यत्र कार्यः कस्य कार्याणि नादबिन्दु बीजानि पराशक्तेः तस्याः अतीव सूक्ष्मत्वं सूक्ष्मतरत्वं सूक्ष्मतमत्वं तो उत्तरोत्तरस्य कारणत्वात् कारणत्वं पूर्वपूर्वापेक्षया उत्तरोत्तरस्य सूक्ष्मत्वं च आगमोक्तम् अनुवदन् पराम्बां स्तौति पठ्यताम् बिन्दुरक्षरमयं क्रियामयम् बिन्दुरक्षरमयं क्रियामयं यो नियन्त्रयति बुद्धिलक्षणः यो नियन्त्रयति बुद्धिलक्षणः नादयिष्टतनुरस्य कारणम् नादैष्टतनुरस्य कारणं त्वं परित्रितयधर्मरूपिणी त्वं त्रितयधर्मरूपिणी क्रियामयं किं बिन्दुः अक्षरमयं बिन्दुरक्षरमयं क्रियामयं यः बुद्धिलक्षणः नियन्त्रयति बुद्धिलक्षणः नादः बिन्दुः अक्षरमयः क्रियामयं और बुद्धिलक्षणः नादः एतान् नियमयति इष्टतनुरस्य नाद इष्टतनुरस्य कारणं त्वं परे त्रितयधर्मरूपिणी त्रितयधर्म बीज बिन्दु नाद बिन्दु नाद बीज बिन्दु नाद नादबिन्दु बीज इति त्रिविधं रूपमापन्नाः भगवती एव त्वं परे त्रितयधर्मरूपिणी हे परा अत्र पराम्बिका इति यद्यपि परा अपरा परात्परा और कालकर्षिणी इति चतुर्णां ग्रहणं भवति तथापि मुख्यत्वात् परायाः यद्वा इतरान् वाक्भेदान् अपेक्ष्य तत्र मुख्यत्वात् परायाः एव अत्र प्रसङ्गः अतएव हे परे बीजरूपे परावाग्रूपे च शिवे यस्तव इष्टतनुरिष्टा तनुर्यस्य स तथोक्तौ नादो बुद्धिलक्षणो बुद्ध्या एव लक्ष्यमाणः न तु श्रोत्रेण तत्र नादस्य बोधगम्यत्वात् बुद्धिगम्यत्वम् एव अनेन बुद्धिः मध्यमा संस्थिता अतएव नादः मध्यमा वाग्रूपेण बुद्धौ स्थितः न तु श्रोत्रेण अक्षरमयं शब्दात्मकं क्रियामयं क्रियाशक्त्यात्मका समुपाद्यम् अर्थात्मकं च जगत् कारणत्वेन नियन्त्रयति नियच्छति नियामको भवति उत्त्रिधा भेदमापन्नाः नादबिन्दुबीजाकृतिः तेषु क्रियामयः किं नादः भवति बुद्धिसन्निविष्टाः तो तत्र नाददिशा एव सर्वे प्रत्यया बौद्धा भवन्ति अक्षरमयं शब्दात्मकं क्रियामयं क्रियाशक्त्या समुत्पाद्यम् अर्थात्मकं च जगत् कारणत्वेन नियन्त्रयति यत् कारणरूपेण कार्यं कारणः कार्यं कारणः कार्यकारणं कार्यं कार्यं व्याप्य कार्यं नियमयति एवमेव परात्मिका भगवती अपि कार्यरूपम् अर्थं
तत्र नाद इति जगत्कारणत्वेन नादरूपात्मकं जगत् और कारणरूपात्मक शब्द अर्थात्मकं जगत् नियन्त्रयति नियच्छति नियामको भवति नियमयति यश्च अस्य नादस्य कारणं बिन्दुः तौ द्वौ संकलय्य परारूपा त्वां चित् त्रितयधर्मरूपिणी नादबिन्दुपराख्यरूपस्य त्रितयस्य यद्धर्मं रूपं नादबिन्दुत्वं परात्वं चेति तत्र परात्वं बीज इति पूर्वमेव साधितम् तो त्रितयस्य नादत्वं बिन्दुत्वं और परारूपत्वं तद्वतो नादबिन्दु परारूपा त्वमेवासि अत्र बीज इत्यस्य बीजरूपे परावाची बीजरूपेण अर्थात् आर्ति श्राब्दी च सृष्टिः संपूर्णं सदात्मकं चिदात्मकं और सुखात्मकं जगत् पराम्बिकायां बीजरूपेण निहितं भवति अतएव पराम्बा बीजरूपा तत्र उक्तं सकारेण त्रिदयं व्याप्यम् औकारेण चतुष्टयं विसर्गेण महादेवी पराव्याप्तिरुदारता संपूर्णं सृष्टि तत्र वर्णात्मकं भवति विमर्शः और अर्थात्मकं भवति अत्र आर्थी नाम षट्त्रिंशत् तत्त्वान्तरवर्ती शिवादि धरण्यन्तं पृथ्वीपर्यन्तस्य प्रपञ्चस्य नियामकत्वं भवति भगवत्याः पराम्बिकायाः और अकारादिवर्णानाम् अकारादिस्वराणां शिवात्मकानां ककारम् आरभ्य और क्षहकार यद्वा हकार पर्यन्तानां व्यञ्जनानाम् अपि नियामकत्वम् येषाम् अका च ट त प य ष अकारादि येषां तत्र संयोगादिभिः एव वाक् आर्थी तत्र भवति शाब्दी सृष्टिः प्रसरति आदिक्षान्तमहर्निशं तु नदति या शब्दराशि परा पश्यन्ति द्युतमध्यमा खलु परा तस्या परा वैखरी ईके सरस्वत्याः स्तवने वर्तते कस्मादम्ब विलम्बसे कुरुकृपां केनापि रूपेण मे जिह्वाग्रे वससन्निधेः हृदयं वाग्देवि तुभ्यं नमः तन्निर्यातु ममास्य कुञ्जकुहरा धारादिभूषा तिरस्कारिण्यो सुखपूर्वबन्धुहृदया चेतो हनन्त्यो गिरः हे भट्ट जी जी स्वामी जी। यदि यस्य अनुशीलनं क्रियते तर्हि महासारस्वतः भविष्यति जी स्वामी जी। अच्छा जी तो ये अत्र परायाः बीजात्मकत्वं नादस्य बुद्धिसन्निविष्टत्वं और शाब्दी आर्थी च सृष्टिः भगवत्या कथं नियम्यते अस्य व्यापारः अधिगतं भवता सम्यक्तया जी स्वामी जी। अत्र बिन्दोः पराशक्तिजन्यत्वे नादबिन्दुबीजरूप कार्यस्वकार्यभेदेन स्थूलसूक्ष्मपराभेदेन वा त्रैविध्ये बिन्दोष्नादकारणत्वे प्रपञ्चसारप्रमाणम् बिन्दुः नादकारणम् अत्र किं लिखति शिवानन्दनाथः अस्मिन् मातृकाचक्रविवेकस्य व्याख्यायां नादः बिन्दुकारणम् इति भारतीयानां व्यवहारः नादः बिन्दुकारणं भारतीयाः तत्र इंडियन नहीं भारतीयानां ये भारत्यां प्रतिभायां रताः इति भारतीया भारतः और तस्मिन् तेषां भावः भारतीयत्वं नादः बिन्दुकारणम् इति भारतीयानाम् अभिव्यवहारः भारतीयानां मते बिन्दोः नाद बिन्दु पराशक्तिजन्यत्वे तत्र बिन्दोश्च नादकारणत्वे प्रपञ्चसारः प्रमाणं बिन्दोः नादकारणत्वे अत्र बिन्दोः नादकारणत्वं नाम नादात् बिन्दुसमुद्भवः सच्चिदानन्दविभवात् सकलात् परमेश्वरात् आसीत् शक्ति ततो नादः बिन्दुसमः न बिन्दुसमुद्भवः अत्र नादात् बिन्दु पंचमी समासः वर्तते नादः बिन्दुसमुद्भवः सा तत्त्वसंज्ञा चिन्मात्रा ज्योतिषः सन्निधेः तथा विचिकीर्षुर् घनीभूता क्वचिदभ्येति बिन्दुतां स एव तत्त्वसंज्ञा चिन्मात्रा ज्योतिषः सन्निधेः घनीभूता बिन्दुतामप्येति
कालेन भिद्यमानस्तु स बिन्दुर्भवति त्रिधा स एव बिन्दुः कालेन यस्य पूर्वं द्विवारम् आवृत्तं पुरापि कस्मिंश्चित् प्रसङ्गे उदाहृतम् आसीत् स्थूलसूक्ष्मपरत्वेन तस्य त्रैविध्यम् इष्यते स बिन्दुनाद बीजत्वभेदेन च निगद्यते। तो स एव नादः घनीभूतः बिन्दुः बिन्दुतामभ्येति बिन्दुश्च पुनः नाद बिन्दु बीज भेदेन त्रिधा विभजति। अत्र नाद बिन्दु भेदेन त्रिधा भेदमापन्नः स नादः स बिन्दुः अत्र बीजरूपे बिन्दुः अत्र द्वितीयः बिन्दुः अपरः बिन्दुः इति मन्यते। तद्वत् नादः अपि अपरः मन्यते। अथ साम्प्रतं निस्तरङ्ग शिवत्व शिवचित्पयोनिधेः आद्यः स्पन्दः इच्छाशक्तिरूपः प्रथम ऊर्मिः स्वेच्छाया प्रथमा त्रुटिः अनुत्तरः निस्तरङ्गः सुप्रकाशात्मा सुसंविदाकारः परमेश्वरः यदानीं सृष्टुकामः सृष्टुकामः स्वस्वातन्त्र्यशक्तिं स्वातन्त्र्यशक्तिरेव तस्य इच्छाशक्तिर्भवति। अतएव परं पारमेश्वरी इच्छाशक्तिरूपः प्रथम ऊर्मिः भवति प्रथमस्पन्दः। स्पन्दे स तस्य प्रथमः स्पन्दः इति आगमिकैः स्पन्दकारिकादौ अस्य व्याख्यानं वर्तते विस्तरः वर्तते। तो प्रथमा इच्छाशक्ति से इच्छाया प्रथमा त्रुटिः द्वितीया त्रुटिः ज्ञानशक्तिरूप प्रथमः इच्छा द्वितीया ज्ञानशक्तिः त्रुटिः इति प्रथम ऊर्मिः इति पदेन त्रुटिरेव अत्र अविवद ऊर्मिः नाम ऊर्मयः लहर्यः। तो निस्तरङ्गः यदानीं किमपि तस्मिन् क्षोभादिरहितः और क्षोभादिरहितः शिवः चिदाम्बुधिः वर्धते तो तस्मिन् इच्छादिवशात् तरङ्गाः शिक्षोन्मेषः तत्र क्रियोन्मेषः ज्ञानी जप्त्युन्मेषः एवं विधाः तरङ्गा ऊर्मयः ततः उद्गच्छन्ति उद्गच्छन्ति उद्भवन्ति। तो प्रथमा ऊर्मिः इच्छाशक्तिरूपा द्वितीया ऊर्मिः ज्ञानशक्तिरूपाः तृतीया क्रियाशक्तिरूपा। गौनम् जी स्वामी जी। इच्छा ज्ञान क्रिया इति एतासाम् ऊर्मीणां भवति। तत्र ऊर्मिः त्रुटिः इत्यपि अस्य भवति यतोहि एकस्मिन्नेव त्रुटिपाते तेषां सर्वेषां तु ज्ञानेच्छा क्रियादीनाम् इदानीमपि सर्वव्यापकत्वात् एतेषां कश्चित् प्रयोगादिभिः और एभ्यः प्रयोगनैः किं भवति तेषाम् उपायैः एतेषाम् इदानीमपि ऐकलौल्यम् और स्वहृदये एतेषाम् अनुभवः क्रियते आगमिकैः तान्त्रिकैः। क्रियाशक्तिरूपस्तु तृतीयो चिद्विश्वस्य कारणम् एतदूर्मित्रयं शक्तिरूपायाः अच्छा क्रियाशक्तिरूपं तु तृतीयो अचिद्विश्वस्य तत्र पृथिव्यप्तेजो वायु आकाशादि जडप्रपञ्चस्य कारणम्। प्रथमा ऊर्मिः इच्छाशक्तिः द्वितीया ऊर्मिः ज्ञानशक्तिः तृतीया ऊर्मिः क्रियाशक्तिः। शक्तेः प्राग्जायमानः तृतीयो अचिद्विश्वस्य कारणम् एतदूर्मित्रयं शक्तिरूपायाः शिवसमवायिन्याः अम्बाया इव वपुः न तु शिवस्य। शिवस्तु निस्तरङ्गः चिदाम्बुधिः पौर्णमासी शशधरैवयः प्रस्फुरन् निस्तरङ्गः। स्वतः निस्तरङ्गः सन् यदानीम् अस्मि ज्ञानेच्छा इत्यादि ऊर्मीणां समुद्भवः भवति तदानीं सा तरङ्गायमाना। पुरा तु प्रोक्तं महाकविना परा पश्यन्ति मध्यम इत्यादि सर्वापि चित्समुद्रे चित्सागरे चिदाम्बुधौ सीकरायमानाः। यतोहि गांभीर्यं तस्य अनन्तगाम्भीर्यम् ईदृशं वर्तते तत्र परादिक्षोभाः तत्र केवलं सीकरोपमाः। इहापि तत् वपुः न तु शिवस्य। तो पूर्मित्रयं शक्तिरूपायाः शिवसमवायिन्याम्बाया एव वपुः शिवस्य निरवयवत्वात् निस्पन्दस्य निर्विकारः निस्पन्दनम् अत्र जडत्वादिवपेक्षया न भवति। लोष्यकाष्ठादीनां विनिस्पन्दत्वं प्रसिद्धं लोके
किन्तु अत्र महिम्नि अवस्थितस्य शिवस्य स्वप्रकाशात्मना भरितस्य स्वप्रकाशात्मना पूर्णतया व्याप्तस्य पूर्णस्य परमेश्वरस्य निस्पन्दनम् उक्तम्। निर्विकारस्य इति निर्विकारस्य इति एतमर्थम् एतम् अर्थनिकरम् आगमसम्मतम्। निर्विकारस्य तत्र विकारादिक्षोभादिरहितस्य परमेश्वरस्य अत्र निस्पन्द इत्यर्थः आगमसम्मतं दिदर्शयिषुः शिवशक्तिमीश्वरीं स्तुत्वा प्रवणीकरोति। शिवशक्तिमयी शिव शिव समवायिन्या अम्बाया एव तद्भवति इच्छा ज्ञान क्रिया इत्यादि प्रसरः स्वतः शिवस्य निस्तरङ्गत्वात् अस्य तत्र उच्छलनं न भवति। निस्तरङ्गत्वम् और किं भवति पूर्णत्वं भवति। तो एतत् सर्वम् आगमसम्मतम् अर्थनिकरम् आगमसम्मतम् आगमे आगमशास्त्रे तत् सर्वम् अस्य उपोद्बलकत्वेन आगमशास्त्रम् अत्र उदाह्रियते महाकविना। उद्यम प्रथम ऊर्मिरुत्तरो उद्यमः प्रथम ऊर्मिरुत्तरो निस्तरंग शिवचित् पयोनिधेः निस्तरंग शिवचित्पयोनिधेः प्रागचित पद परिग्रहात् तव प्रागाचित्पद परिग्रहात्तव व्योमनीश्वरि तनुर्महोदय। व्योमनीश्वरि तनुर्महोदयः। निरवयवस्य उभयोः अपि तत्र अशरीरित्वं प्रसिद्धं शिवयोः। तत्र शिवयोः तनोः शरीरस्य उदयः कुतस्मात् भवति? तो तत्र उद्यमः प्रथम ऊर्मिरुत्तरो प्रथम ऊर्मिः भवति इच्छात्मिका। निस्तरंग शिवपयोनिधेः निस्तरंगः शान्तः शिवचिद्रूपो यः पयोनिधिः तस्य प्रथम उद्यमः आद्यस्पन्दः इच्छाशक्तिरूपः प्रथम ऊर्मिः प्रथमस्तरङ्गः। प्रथमस्तरङ्ग इच्छायाः प्रथमस्पन्दत्वमुक्तं मालिनी विजयोत्तरतन्त्रे तृतीयाधिकारे। या सा शक्तिर्जगद्धातुः कथिता समवायिनी इच्छा त्वं तस्य सा देवी सशिक्षोः प्रतिपद्यते। समवायिनी जगद्धातुः परमेश्वरस्य या शक्तिः कथिता पूर्वतरे श्लोके सा शक्तिः इच्छात्वं तस्य सा देवी तस्य परमेश्वरस्य सा इच्छात्वम् अत्र त्वत्वो इत्यस्य सम्बन्धे त्वत्वो भवति। इच्छात्वम् इच्छात्वं नाम इच्छा अस्य अस्ति इति इच्छात्वम्। कथं ये सन्धि की मध्य गर्ग महाभागा न आगता। रामचंद्र जी सुनते आचार्य चरण कमल नारायण। इच्छात्वं तस्य सा देवी शिशिक्षोः प्रतिपद्यते। तस्य शिशिक्षोः सा शक्तिः इच्छात्वं प्रपद्यते। तत्र इच्छा इति इच्छाशक्तिरेव इच्छात्वम्। एवम् आचार्य स्वार्थे तुल प्रत्ययः इच्छात्वम् आप्नोति शक्तिस्तु स्वरूपेण आनंदमयी या यद रूपिणी वा स्यात् किन्तु बाह्ये शिक्षा रूपेण तत्र परिणमनं जायते इत्यर्थः। स्वातंत्र्य शक्तिः वर्तते। एवं तर्हि तत्र इच्छात्वम् स्वातंत्र्य शक्तिः शिशिक्षोन्मेषवशात् इच्छात्वं प्राप्ता। एवम् आचार्य एवं ज्ञान शक्ति क्रिया शक्त्योः स्वरूपमपि तत्रैव। सैकापि सति अनेकत्वं यदा गच्छति तत्शृणु एवमेतदिति ज्ञेयं नान्यथेति सुनिश्चितम्। एकापि सति अनेकत्वं यथा गच्छति तत्शृणु एवमेतदिति ज्ञेयं नान्यथा इति सुनिश्चितम्। अत्र षष्ठे श्लोके आगम सिद्धान्तम् आगम शास्त्रस्य सारम् अत्र नाराधान्तितं वर्तते। एकापि सा तत्र पुरा एका या स्वातंत्र्य शक्तिः परमेश्वर विना भावभूता या अनेकत्वं पंचधात्वं पंचधा विभजति तत्शृणु एवमेतदिति ज्ञेयम् इत्येव सर्वपूर्णम् आगमशास्त्रस्य उपजीव्यम् एतत् यत् पंचधा विभक्ता सा शक्तिः आपाततः एका एव
सा च पुनः परमेश्वर अविनाभावभूता एवमेतदिति ज्ञेयं नान्यथा इति सुनिश्चितम् एतावता ज्ञानेनैव सम्पूर्णं मार्गं शास्त्रम् आसादितं भवति ज्ञापयन्ति जगद्यत्र ज्ञानशक्तिर्निगद्यते एवं भूतमिदं वस्तु भवत्विति यदा पुनः तत्र ज्ञानशक्ति इच्छात्वं गताः सा एव ज्ञानशक्त्याकारता स्फुरति ज्ञापयन्ति जगदत्र तद् घटपटादीनां घटत्व पटत्व इत्यादि ज्ञापयित्री या शक्ति सा ज्ञानशक्तिर्भवति एवं भूतमिदं वस्तु भवतीति यदा पुनः जाता तदेव तदवत् तत् कुर्वत्यत्र क्रिया उच्यते एवमेव यत् भवति यथा यद् भवितव्यं तथैव भवति यद्यथा भवति तत्तथा न चान्यथा ये भर्तृहरिणापि उक्तं वैराग्यशतके स्वयं भवति यद्यथा भवति तत्तथा न चान्यथा तो एवं ज्ञाते सति अनेन किं कर्तव्यं यथा घटादिज्ञाने सति अपि घटेन भवननिर्माणादिकं न क्रियते अस्य कार्यं नास्ति जलाहरणम् एव अस्य कार्यं वर्तते इत्यादिवत् तत्र येन निर्णीयते तस्य नाम भवति क्रियाशक्तिः येन निर्णीयते तद्भवति ज्ञानशक्तिः ज्ञात्वा यद् क्रियते तद्भवति क्रियाशक्तिः अनेन प्रथमपदं काकाक्षी न्यायेन उभयत्रापि सम्पद्यते प्रथमपदं किम् उद्यमः प्रथम ऊर्मिरुत्तरो उद्यमः तो काकाक्षी न्यायेन उद्यमः उभयत्र ये संगच्छति अचित पद परिग्रहात् अचितो जड़जातस्य अचित पदेश अचित पदे प्राग अचित पद परिग्रहात् तव उद्यमः ज्ञान और इच्छा इति उभयोः काकाक्षी न्यायेन उभयोः द्योतकत्वं भवति उद्यमः प्राग अचित पद परिग्रहात् तव आदौ यद् अचित पदम् अर्थात् क्रियाशक्ति प्रधानं क्रियाशक्त्या अचित पदं जडं जड़जातस्य यत्पदं कारणत्वेनाश्रयः क्रियाशक्तिरूपाः तद्परिग्रहात् प्राग् यात् तव ज्ञानं शक्तिरूपा तनुः सा महोदयो महान्नुदीयमानो व्योमनि चिदाकाशो उत्तरो द्वितीय ऊर्मिः तत्र एका प्रथमा ऊर्मिः ज्ञान इच्छा ज्ञानयोः युगवत्तेव प्रतिपादितं तदनन्तरं द्वितीया ऊर्मिः पृथक्तया व्योमनि चिदाकाशे द्वितीया ऊर्मिः अर्थात क्रियात्मिका ऊर्मिः क्रियात्मकः स्पन्दः भवति इति प्रतिपादितम् अथेदानीं ये काकाक्षिन्यायः जानाति काकाक्षिन्यायः किं भवति भट्टजी काकाक्षिन्यायः भवति यथा काकः एकेनैव अक्षणा उभयत्र पश्यति पश्यति न वा काकः ये कश्चित् तत्र भवति वस्तूनि फलादीनि तो एकेन नेत्रेण तं पश्यति द्वितीयेन अपरेण नेत्रेण अपि तत् पश्यति तो एवं मन्यते यत् काकस्य एक एव अक्षिः भवति तेनैव उभयत्र पश्यति अस्य नाम काकाक्षिन्यायः तत्र काकाक्षिन्यायेन प्रथमे पदे ज्ञानस्यापि द्योतकत्वं ज्ञानस्यापि उद्यमः ज्ञानस्यापि द्योतकत्वं और द्वितीयस्यापि द्योतकम् इच्छायापि द्योतकम् तदनन्तरं क्रियाशक्तिः जडपरिग्रहात् क्रियारूपिः अस्य पृथक्तया अस्य निरूपणं कृतं व्योमनि चिदाकाशे उत्तरो द्वितीया ऊर्मिः जडप्रपञ्चस्य पञ्चमहाभूतात्मिका यद् भूतात्मकं यत् अचित् प्रपञ्चं तस्यापि तस्य क्रियाशक्ति प्राधान्यात् क्रियाशक्तिः तस्य कारणं भवति तस्य पृथक्तया निरूपणं कृतम् अत इदानीं व्याचित् गगनचरी आद्यस्पन्दरूपा एषणा शक्तिः सा ज्ञानशक्तिः समुत्पादानन्तरं क्रियाशक्त्याः तत्तदर्थाकारेण प्रसारिता सती इन्द्रियगोचरत्वमापन्ना वाग्व्यवहारेण गोचरा भवति इति इयमर्थम् आगमसम्मतं प्रदर्शयन् एवमर्थाकारेण विवृत्तमात्र शक्तिः स्वयं स्वरूपज्ञापनाय मातनं कार्योपन्यासमुखेन स्तुतया प्रगुणयति तो या आद्यस्पंद रूपा ऐषणा शक्ति
स्पंदरूप ऐषणा शक्तिः भवति इच्छाशक्तिः। ऐषणा इच्छापर्यायः। सा ज्ञानशक्ति समुत्पादानन्तरम् अत्र ज्ञानेच्छा क्रिया इत्यादीनां पौर्वापर्यक्रमः कीदृशं स्यात्? कीदृशः पौर्वापर्यक्रमः कीदृशं तत्र अस्तु पौर्वापर्यं कीदृशं भवति तस्य आगमशास्त्रानुसारी व्याख्या इदानीं क्रियते। तो सर्वादौ ज्ञानशक्तिः ज्ञानशक्तिसमुत्पादानन्तरम् ऐषणाशक्त्या ज्ञानशक्तिः उत्पद्यते। तदनन्तरं क्रियाशक्त्या तदर्थाकारेण प्रसारिता सति सा ऐषणाशक्तिः ज्ञानशक्तिसमुत्पादानन्तरम् ऐषणाशक्तिः एव, यतोहि जिगमिषा जिज्ञासा और चिकीर्षा तत्सर्वं ऐषणाशक्तेः प्राधान्येन प्रामुख्येन भवति। अत एव ऐषणाशक्तिरेव तत्र प्रामुख्यं भवति। ये ऐषणा सति इन्द्रियगोचरत्वमापन्ना सा एव इच्छाशक्तिः ज्ञानक्रियादिविधौ ज्ञानक्रियादिभिः ऐक्यं प्राप्नुवती सति इन्द्रियगोचरत्वम् आपन्ना। इन्द्रियगोचरत्वम् अर्थात् वाग्व्यवहारगोचरा वैखरी इत्यादि दशासु दशां प्राप्नोति भवति इति अयमर्थम् आगमसम्मतम्। एवं अर्थाकारेण विवृत्तं मात्र शक्तिः अर्थाकारेण विवृत्तं व्यापकं व्यापिकां मातृशक्तेः स्वयं स्वरूपज्ञापनाय मातरं कार्योपन्यासमुखेन स्तुत्या प्रगुणयति। मातरं स्वस्वरूपज्ञापनाय तो तत्र स्वयमेव वर्तते। महाभाष्ये एकम् उदाहरणं वर्तते। उतैनं पश्यन् ददर्शवाचम् उतैनं पश्यन् ददर्शवाचम् उतैनं शृण्वन् न शृणोत्येनाम् उतैनं पश्यन् ददर्शवाचम् उतैनं शृण्वन् न शृणोत्येनाम् उतो तस्मै तनभग्भं विसस्रे जायेव पत्यौषधी सुवासाः। वाक् शृण्वन्नपि वाचां पश्यन्त्यादि विभागाः कस्मिन् अर्थे कस्मिन् वाची अर्थेन कीदृशः सम्बन्धः कस्य कस्मिन् वाची अर्थस्य प्राधान्यं क्वच शब्दस्य प्राधान्यम् इति सम्यक् वाचं शृण्वन्नपि जनाः न शृण्वन्ति। कथं? यतो हि तैः व्याकरणादिज्ञानं यद्वा योगेनापि भवति अधिष्ठेनापि भवति व्याकरणाध्ययनेनापि भवति। शब्दार्थयोः योगिभ्यः व्याकरणशास्त्रम् अनधीत्यपि यथा पतञ्जलि पाणिनि प्रभृतयः येभ्यः यद्व्याकरणं लिखितं तस्य पूर्ववर्ती व्याकरणज्ञानं विनापि तैः नियन्मानं ये सर्वज्ञकल्पाः ते अभवन् तद्वद् योगिनः अपि शब्दार्थयोः संयमेन सर्वभूतऋतम् अर्थात् व्याकरणपदार्थयोः ज्ञानं ते अंजसैव प्राप्नुवन्ति। भद्रहरिणापि स्वीकृतम्। योगेन अदृष्टेन अपि यदा सत्यतपसः पुण्यवशात् पुण्येन सरस्वत्याः वाग्देवतायाः कृपया अपि वाचाम् अर्था उतै तस्मै तनभग्ं विसस्रे भक्तिवशात् भक्तिभावेन आराधनया वाक् स्वयं स्वात्मानं विवृणुते आत्मनः रहस्यं साधकं यद्वा योगिनं प्रति ज्ञापयति। तो स्फारिता स्वरूपज्ञानाय मातरं कार्योपन्यासमुखेन स्तौति हे जननी। स्फारिता जननि सेयमेषणा पारिता जनति सेयमेषणा स्फारिता जनति सेयमेषणा जनति जननी वा पाठे जननी इति पाठः समीचीनः। स्फारिता जननि सेयमेषणा जनति इति स्थाने जनति इति पाठ यतो हि टीकाकारेण व्याख्याकारेण ये जननी इत्येव लिखितम्। जी शिवम मणि जी संप्राप्ताः प्रणमन्ति स्वामिचरणः। जी स्वामिचरणः। ये चिरगगन चंद्रिका वर्तते ग्रन्थः पुरतः नास्ति। अस्ति स्वामिचरणः। 44तमः श्लोकः विचार्यते अस्माभिः। जी स्वामिचरणः। स्फारिता जननि सेयमेषणा
खेचरत्वसमुपाश्रिता दिशि अक्षचक्रमनुजगमुषी गवी प्राप्तगोचरपदा भव स्वयं। हे जननी, हे जननी, इयमेषणा स्फारिता, स्फारिता किंचित आश्यानं प्राप्ता। इच्छाशक्ति ही आश्यानतां प्राप्ता, किंचित किम उच्छूनतां प्राप्ता, किंचित किंचित स्थूलताम् आपन्ना, सा एव किं भवति, खेचरत्वं समुपाश्रिता दिशि। खेचरत्वं, खेचरत्वं किम, खे इंद्रियाणां खे आकाशे चरती इति खेचरी खेचरत्वभावं प्राप्नोति। पुरा अंतःकरणावच्छिन्ना तो बुद्धिसन्निविष्टा वाक् भवति मध्यमा दशायां, वैखरी दशायां भवति, पश्यन्त्यां भवति इच्छाशक्ति इच्छा संपृक्ता, परायां भवति परमेश्वरेण अविनाभावभूता सामरस्यमापन्ना, सा एव किंचित तत्र स्थौल्यं प्राप्ता, स्फारिता, स्फारः तत्र भवति। यद्यपि परमार्थतः स्फारः नाम संकोचैव, परावाक् परमेश्वरेण अविनाभूता सर्वव्यापिनी वर्तते, तस्यां पश्यन्त्यादीनां संकोच एव तावत्। तो परादृष्ट्या भवति संकोचः, और अत्र साधारणदृष्ट्या भवति स्फारत्वं। स्फारिता जननी सेयमेषणा सा इच्छाशक्तिः स्फारिता अर्थात विकसिता वा खेचरत्वम् उपाश्रिता। खेचरत्वं दिशि दिक्षु खे दिक्षु विप्रकृष्टेन चरति इति खेचरी। तो खेचरत्वम् उपाश्रिता चिद्गगनचरत्वं प्राप्ता। अत्र खे इत्यनेन चिद्गगनचर इति चिद्गगनचरत्वम् एव, नो चेत् तत्र एषणायाः साक्षात् ज्ञान और क्रियादिभिः अनन्तरिताः और साक्षात् खेचर्या तत्र वैखरी भावम् एव तावत् प्रसज्येत। अतएव खेचरत्वम् उपाश्रिता। अत्र ख खेचर इत्यस्य चिद्गगने चिद्गगनचरत्वम् चिद्गगनचरत्वम् उपाश्रिता दिशि दिक्षु तत्र देशकालादीनामपि अत्र दिश्यन्ते अनेन इति दिशा। तत्र परोपर्यादि दिशानाम् इदानीं तत्र न भवति तावत् स्फुटतया अभिव्यक्तिः। तो ततः पूर्वावस्थायां खेचरत्वम् अर्थात् चिद्गगने व्यापकत्वं भवति एषणायाः, तेन रूपेण ज्ञानशक्तिरूपे। ज्ञानशक्तिश्च पुनः अक्षचक्र अनुवर्तिनी वर्तते। ज्ञानं विना अकारादि ज्ञानानां चिन्मयातीता। मंत्राणां मातृका देवी ज्ञानानां किं भवति, मंत्राणां मातृका देवी शब्दानां ज्ञानरूपिणी, ज्ञानानां चिन्मयातीता। ज्ञानशब्दा वर्णात्मिका, वर्णा एव तु मंत्राः, वर्णा एव तु शब्दाः। तो अकार क्षकारादि वर्णानां चक्र रूपिणी जगमु अनुजगमुषी अर्थात एतां चक्र रूपेण अनुप्राप्ताः सति तेषाम् अक्षचक्र रूपेण। पुरा एकस्तु अक्षचक्रः पुरा प्रोक्तं सूर्यमण्डलं चन्द्रमण्डलं, अनाहते सूर्यमण्डलं विशुद्धिचक्रे चन्द्रमण्डलं, तस्य अन्तर्वर्ती किमपि भवति। द्वितीयम् अक्षचक्रं भवति अकार चकार इति अष्टवर्गात्मिका। मूलाधारात् परावाक् उदेति सा च भवति स्वाधिष्ठानादिषु चिदग्नि प्राणशक्ति संयोगेन उद्गच्छति, उपरि गच्छति। तत्र भवति मातृकाक्षराणां समावेशः। यासां मित्रा वर्णसदनात् उच्चरन्ती त्रिषष्टि वर्णानत्र प्रकटकरणैः प्राणसंगात् प्रसूतान् तां पश्यन्तीं प्रथममुदितां। प्रथमं परातः उदितां। परा वाक् केनापि कैश्चिदेव पृथक्तया गणिता, यतो हि परा अतैव वाचां सा पश्यन्ती प्रथममुदिता। मध्यमा बुद्धिसंस्था वाचं वक्रे करणविशदां वैखरीं च प्रवद्ये। एवं क्रमेण भवति अक्षचक्रम् अनुजगमुषी। अक्षचक्र अक्षाकारताम् अकारादिक्षकार वर्णाक्षर भावं प्राप्नोति। अक्षचक्रं चक्रादि समूह। अत्र अक्ष इति अक्षचक्र इत्यनेन भवति ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि
और मन बुद्धि चक्षुरादि तो तद अक्षचक्रम अनुजगमिषि अक्षाणाम इंद्रियाणि इंद्रिय चक्षुरादि इंद्रिय समूहम समूहाकारतां प्राप्ता और तत्तद विषय रूपरसाद्याकारेण अनुजगमिषि अनुप्राप्ता सति गविवाचि प्राप्त गोचरपदा अत्र गवी इति पदेन अक्षचक्रम इति असमंजसम तत्रस्य बहु शास्त्राः वर्तते शिवदृष्टि शास्त्रे शिवदृष्टिशास्त्रे अस्य सोमशंभुना अस्य बहुशास्त्रार्थं तत्र पूर्वपक्षः कथयति अक्षचक्रेषु वाचामपि अन्तर्भावः श्रोतृत्वचक्षुजिह्वारसनाघ्राण वाक्पाणिपादवस्तुपायुः तत्र नव इन्द्रियाणि अपि सन्ति अवशिष्टानि केवलं वाचि एव कियत् वैशिष्ट्यं वाचामेव तत्र वागेव सर्वम् अनुवर्तते और नसोसि प्रत्ययः लोके यः शब्दानुगमात्रिते तत्र शब्दादि अत्र वाचामेव तावत् ईदृशः बहुकारः कथं वर्तते तो मम्मदेवी गवी इति वाचां गौ नाम वाक् गवी अस्य अधिष्ठा तत्र कस्मिन् सप्तम्याम् अधिकरणे वाची गवी वाची प्राप्तगोचरपदा वाग्व्यवहार विषयत्वं प्राप्ता अर्थात वाग्व्यवहार विषयत्वं वर्णाक्षरमयी सति वर्णाक्षरादिक्रमेण प्राणचिदग्नि इति संयोगेन उदगच्छति बुद्ध्यादिसंयोगेन वैखरी दशां प्राप्ता खेचरत्वम् उपार्षिता दिशि दिक्षु अर्थात श्रवण सर्वेन्द्रियगोचरा भूत्वा सा वाक् स्वयं किं भवति प्राप्तगोचरपदा भव स्वयं भव अवगता भव प्राप्तगोचरपदा वैखरी दशां वैखरी दशां भजस्व वैखरी दशां प्राप्नुहि एवं जननीत्वेन तत्र सर्ववाचां किं वर्तते वाचां उद्गम वाचः यतो वाचो प्रवर्तन्ते यद्वा वाक् तत्त्वस्य ज्ञाने सति वचोभिः यन्निरूपते तच्च ज्ञातं भवति अतएव वागात्मिका भगवती कार्योपन्यासेन सा एव भगवती इदानीं स्तूयते तो अक्षचक्रमनुजगमुषी गवी अक्षचक्र कर्णेन्द्रिय इत्यादि अंतःकरण बहिष्करण और इत्यादि रूपेण जगमुषी अनुजगमुषी अंतःकरण रूपेण अभिव्यज्यमाना इत्यपि अस्य अर्थः श्लिष्टः प्रतीयते हे जननी खेचरत्वमुपार्षिताः चितकृतनचरत्वं प्राप्ता सेयं या पूर्व शिवचित्पयोनिधेः प्रथम ऊर्मित्वेन उक्ता सा इयं मेषणा इच्छाशक्तिः दिशि दिशि ज्ञानशक्तिसमुत्पादानन्तरं क्रियाशक्त्या तत्तदर्थाकारेण स्मारिता अत्र मध्ये अस्य मध्ये इच्छाशक्तिरेव ज्ञानाकारेण शाब्दीं सृष्टिं सृजति तदनुकूला आर्थी सृष्टिः क्रियाशक्तेः व्यापारः किन्तु उपरि यदि पुरा प्रोक्तम् अचिदात्मकत्वं तो आर्थी सृष्टिः तु अचित् न भवति आर्थी सृष्ट्यां केचन एव केषाञ्चिदेव अचित्वं भवति आर्थी सृष्टि क्रियाशक्तिः आर्थी सृष्टिरूपेण स्फुरति प्रवर्धिता सति अक्षचक्रं चक्षुरादिन्द्रियसमूहं रूपरसाद्याकारेण अनुजगमिषि अनुप्राप्ता सति गवी वाची प्राप्तगोचरपदा वाग्व्यवहार विषयत्वं प्राप्ता भवति एवं सर्वार्थाकारेण विवृत्तैषणा रूपायाः त्वं स्वयं जाता ज्ञाता अवगता भव तो स्वयं अवगता भव स्वयं स्वात्मानम् आविष्कुरु तत्र क्वचिदस्याः परमं जगाम वचोभिः सर्वं निरूप्यते वाक्तत्वं केन निरूपयितुं शक्यते अतैव वाचां तत्र वेदेऽपि वर्तते आविराविर्मयेधस्य एधि वेडस्य महानि स्तः श्रुतं मे महाप्रासीः ये मा मद्कृते वेदस्य महातात्पर्यम् एधि उपस्थापय यत्र वचोभिः सद्वितीयस्य निरूपणं स्यात् तत्र तु समीचीनं तत्र तु वचोभिः यद् तत्र घटपटादीनाम् इव सर्वं निरूप्यन्ते किन्तु यत्र वचोभिः वाचां निरूपणं स्यात् यत्र वाचां निरूपणं वचोभिः कर्तुं न शक्यते तद् योगिभिरेव
नादानुसन्धानेन यद्वा वाचां योगेन अदृष्टेन आराधनेन तद्रूपसंवित्तये एकः ये श्लोकः वर्तते तस्मिन् लघुस्तवने आरभट्या शशिखण्डमण्डितजटाजूटनिर्मण्डस्रजां तत्र एवं विध तद्रूपसंवित्तये त्वां नौमि तद्रूपसंवित्तये नौमि तद्रूपसंवित्तये अर्थात तव ज्ञानं तव पारमार्थिकं ज्ञानम् अधिगन्तुम् अहं त्वां नौमि एवं यहापि गवि प्राप्तगोचरपदा स्वयं भव भव स्वयं स्वयं प्राप्तगोचरपदा भव वाचां यत् सूक्ष्मं रूपम् किं वर्तते चत्वारि वाक् परिमिता पदानि तानि विदुर्ब्राह्मणा ये मनीषिणः गुहात्रीणि निहिता नेङ्गयन्ति तुरीयं वाचो मनुष्या वदन्ति गुहात्रीणि निहिता नेङ्गयन्ति नेङ्गयन्ति नाम अर्थ तत्र शब्दार्थयोः विभागस्य अस्पष्टत्वात् तत्र बोधगम्यः नास्ति बुद्धौ तत्र बुद्धिसन्निविष्टे विषये बुद्ध्या बुद्धिव्यापारः नास्ति अस्ति वा रामचन्द्रमहाभागा वाङ्मनि व्यापाराभावात् आत्मनि सहस्रणाम् अनवच्छिन्ने बुद्धिव्यापारः तु न भवितुमर्हति सत्यम् आचार्य यत्र केवलं निरूपणाय काश्यते एव एव भवताम् एकस्मिन् विद्युद्गोष्ठ्यां तत्र अहमपि आसं तत्र विचार्यते स्म यत् सर्वे अस्य नागेशभट्टदिशा सर्वेपि प्रत्यया बुद्धिसन्निविष्टा एव केयूरवान् अंगदी के वृत्तवाहु देवदत्तः तो तत्सर्वं बुद्धिसन्निविष्टः किन्तु बुद्धिसन्निविष्ट तत् केवलं शक्ति तत्र शाक्तार्थ विषये एवं भवति बुद्ध्यातीतापि सन्ति बुद्धिसन्निविष्टापि भवन्ति और बौद्धापि भवन्ति तो अत्र बुद्धि असन्निविष्टाः बुद्धिसन्निविष्टा भगवती वागात्मिका नादात्मना बीजात्मिका वा भगवती सम्प्रार्थ्यते प्राप्तगोचरपदा भव अत्र प्राप्तगोचरपदा इत्यनेन वैखरीदशां दशायाम् अवतर इत्येव अत्र प्रतीयते वैखरी सर्ववाचसु प्रशस्ता प्राप्तगोचरपदा वाग्व्यवहार विषयत्वं प्राप्ता भवति अत्र भवति इति लडर्थः भव इति मन्ये लिङ्गलकारः वर्तते आशिषि यद्वा भव अत्र लिङ्गार्थे लट् इति वा स्यात् नेतत् जनति इति पाठः समीचीनं न प्रतीयते जननी इति पाठे सम्बुध्यन्तं सम्बुध्यन्ते सति भव इति पदस्य एवमेव अर्थः भव इति आशिषः आशीर्लिङ्ग एव प्रति भवतु भूयतां गोचरपदा भूयतां भव स्वयं यतो हि अस्माभिः तत्र बुध्यति इति अस्माकं गतिः न शक्यते अत एव स्वयं स्वात्मानम् आविष्कुरुत्येव अर्थः समीचीनं प्रतीयते कथं भगवन् सत्यमाचार्य एवमेव अस्ति त्वं ज्ञाता अवगता भव एवं रूपतया उतो तस्मै तनवं विसस्रे जायेव पत्य उशती सुवासा यहापि उशती सुवासा यथा जायेव पत्युः तनवं विसस्रे स्वात्मानं ख्यापयति यापयति एवं अतीव गोपनीयापि भवति स्व रहस्यं मद्कृते आविष्कुरु एवं रूपतया तत्परिज्ञानस्य उपायान्तरैः अशक्यत्वात् तो तत्र तत्परिज्ञानस्य उपायान्तरैरशक्यत्वात् भगवती एव यदा स्वयं स्वात्मानं ज्ञापयति यमैव एष विवृणुते तनुं स्वां तेनैव लभ्यते येष आत्मा इति रीत्या इदानीं भगवती आत्मनः रहस्यं यं कृति यस्मै विवृणोति ज्ञापयति ख्यापयति स एव तथैव तेनैव भगवत्याः रहस्यं भवत्याः रहस्यं अधिगन्तुं शक्यते स्वयं पौरुषयत्नेन
ज्ञातुं न शक्यते। वाचं न विजिज्ञासीत वक्तारं विद्यात्। उपनिषत्सु वर्तते वाचं न विजिज्ञासीत वक्तारं विद्यात्। तत् उपनिषद्भागस्य प्रक्रिया परिशेषित्वात् आगमानाम् उपनिषत् प्रक्रियाः तत् कथम् एतत् कर्तुं शक्यते, तत् कथं करिष्यामः, तत् आगमशास्त्रे नैव ज्ञातुं शक्यते। एवम् आचार्य, प्रक्रियारूपं सर्वम् आगमे एव अस्ति। वाचं न विजिज्ञासीत् वक्तारं विद्यात्। तत्तु लिखितं शास्त्रेषु सर्वेभ्यः अस्य आवृत्तिरेव क्रियते। तु वक्तारं कथं विद्यात्, अत्र अहमर्थस्याविष्करणाय अहमर्थरूपेण अहमहं स्फुरणात्मकं स्वात्मनः विमर्शात्मकं स्वरूपम् आविष्कुरु मत्कृते ज्ञापय इत्यपि पृथ्वीज्ञानं भवति। अस्य बौद्धः वा तत्र बौद्धः प्रत्ययः तु न भवितुमर्हति। बुद्धिः तु भवति पश्यन्ति मध्यमादशायां वाक् बुद्धिसन्निविष्टा भवति। बुद्धिसन्निविष्टा यद् बुद्धिसन्निविष्टा बुद्धिगोचरः तन्न भवितुमर्हति। योगिभ्यः मनोनिग्रहेण एव एवं ज्ञातुं शक्यते। मनोमतं यन्मनसा न मनुते तर्हि उपलक्षणं मन यदि बुद्धेरपि उपलक्षणमेव अस्ति। अतः बुद्ध्याः प्रकाशितः कथं बुद्धिः येन प्रकाश्यते सा बुद्ध्या कथं प्रकाशयितुं शक्यते, स्वयमेव विवृणोति। आत्मलाभ तस्मात् आत्मलाभ प्रार्थना एव आत्मप्राप्त्युपाय आत्मलाभ प्रार्थना एव आत्मप्राप्त्युपायः। अतएव अत्र ज्ञाता भव इति अत्र आशीर्लिङ्गः एव प्रति। यद्यपि अनेन टीकाकारेण भवति इति लडर्थे भव इति लडर्थे लोङ् इति लिङ्ग इति स्वीकृतम्। एवं सर्वार्थाकारेण विवृत्तवैषणारूपेण रूपाः त्वं स्वयं जाता अवगता भव एवं रूपतया तत्परिज्ञानस्य उपायान्तरैः अशक्यत्वात्। उपायान्तरः प्रत्यभिज्ञा एवम् आचार्य, प्रत्यभिज्ञात्यतिरिक्तैः उपायैः अधिगन्तुम् अशक्यत्वम्। यद्वा अर्थान्तरे चा शक्तिरेव पशुभूमिकायां खेचरी गोचरी दिक्चरी भूचरी रूपैः अशेषैः प्रमाक्रियन्तःकरण बहिष्करण भावस्वभावैः तत्तद्रूपाणि पारमार्थिकीनि यथाक्रमम् चिदगगनचरी त्वम् अभेदनिश्चयादि आत्मक पारमार्थिक स्वरूप अभेद प्रधात्मक पारमार्थिक स्वरूप सार्वात्म्य स्वरूपात्मक आत्मकानि गोपयन्ति मध्यमादशायां परिस्फुरति इत्यागमोक्तम् अर्थम् उपन्यस्य तत्तच्चक्रैः गोपितं स्वकीयं पारमार्थिकं रूपं स्वयम् आविर्भाव्य ज्ञापयितुं खेचर्यादिशक्तिरूपामं मां प्रार्थयते स्फारिता इति। सा एषणाशक्तिः खेचरत्वमुपाश्रिता पशुभूमिकायां किञ्चित् कर्तृत्वादि आत्मकलादिशक्त्यात्मना गोपित पारमार्थिकचन्द्रिका चिदगगनचरित्वरूपा खेचरी चक्रभावं प्राप्ता दिशि स्फारिता भेदलोचनादि प्रधान बहिष्करण देवतात्मना गोपिता भेद प्रथात्मक पारमार्थिक स्वरूपा दिक्षरी रूपतां प्राप्ता। पारमार्थिक स्वरूपं गोपायित्वा चिरगगनचरित्वेन खेचरी भावं प्राप्त। तत्र खेचरी ख इत्यस्य खे दिक्षु यद्वा आकाशे चरति तो अत्र चिदगगने व्यापकत्वात् खेचरी भावं प्राप्त और अंतः प्रधान बहिष्करण देवता गोपिता भेद प्रथात्मक पारमार्थिक स्वरूपा दिक्षरी रूपं प्राप्त। अक्षचक्रमनुजगमुषी अक्षगोचरतां प्राप्ता सर्वतो व्यवच्छिन्ना आभास स्वभाव प्रमेयात्मना गोपिता सार्वात्म्य रूपा पशुहृदय व्यामोहिनी भूचरी चक्रता रूपतां प्राप्ता। गवि प्राप्त गोचर पदा वाग व्यवहार गोचरत्वं प्राप्ता। भेद निश्चयाभिमान विकल्पन प्रधानान्तःकरण देवी रूपेण गोपिता भेद निश्चयाद्याकार पारमार्थिक स्वरूपा गोचरी चक्र रूपता। तच्चक्रैर्गोपित
पारमार्थिक स्वरूपात्वं हे जननी स्वयं आत्मानं आविर्भाव्य ज्ञाता अवगता भव इति अदृष्टानि पदानि अध्याहृतानि व्याख्येयम्। तो एतावता यत्र प्रार्थना और ये आशिषि यद् भवति तत्र भवति पशुभावः। पशुभूमिकायां यद् भवति तत्र तु भगवती एव स्वयं स्वात्मानं ज्ञापय इत्यादिवत् तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो नमः इति कृत्वा पशुभावः पर्यवसीयते। किन्तु अधुना अतिभूमिकायां सर्वकर्तृत्वादिशक्ति शक्त्यात्मकचिद्गणचरीत्वेन अभेदनिश्चयादि आत्मना गोचरीत्वेन अभेदालोचनादि आत्मना दिग्चरीत्वेन स्वाङ्गकल्पना द्वयप्रधासारम् अप्रमेयात्मना च भूचरीत्वेन पतिहृदय विकसिता। पशुभूमिकायां पुरा यत् प्रोक्तं यत् पशुभूमिकायां भवति खेचरी अत्र अर्थान्तरः भवति अग्रिमे अस्य खेचरी प्रति यत् चतुष्टयं तत् बहिर्भाव अंतर्भाव रूपेण बहिर्मुखता शरीरम अंतर्मुखता शरीरम इत्यादि विपेक्षया वाचाम तत्र भगवत्याः भेदविभागः द्वय इति भेदविभागः अग्रे वक्ष्यति 45तमे श्लोके। तो अस्य श्लोक सन्दर्भमात्रं विचार्य विरमिष्यामः। अभेदालोचनादि आत्मना दिग्चरित्वेन स्वाङ्गकल्प अद्वय प्रधासार प्रमेयात्मना भूचरीत्वेन पतिहृदय विकासिना स्फुरदविखेचर्यादि शक्ति चतुष्टयं सांशं शिवतत्त्वात् बहिर्भूतम् यत्तु द्वैताद्वैत विभाग शून्यं शिवतत्त्व सामरस्यापन्नं चितिरूपं शक्तितत्त्वं तन्निरंशं शिवतत्त्वाद् अबहिर्भूतं च तत्तु न वाग्व्यवहारगोचरीभूतम् इति इमं आगम संप्रदाय सिद्धम् अर्थं मातुः परापर विग्रहोपन्यासमुखेन प्रबोधयन् मातरं नुत्या अभिमुखीकरोति। स्पष्टं भवति बॉबी जी? किंचित किंचित स्वामीचरण। किंचित स्पष्टं भवति। तो पति पटुभूमिकायां तो अल्पज्ञम् अल्पकर्तृत्वं भवति। पतिभूमिकायां भवति सर्वज्ञत्वं सर्वकर्तृत्व अनादिबोधित्व स्वातंत्र्यं लिप्तम नित्यमलुप दृक् शक्तिधामता भवति पतिभूमिकायां अभेद निश्चयादि आत्मना गोचरी अभेदलोचना अभेद आलोचनम् एक अभेद निश्चयः भवति। अभेद निश्चयः भवति यतः ये भो अलग त्वं शिव एव तद्भवति अभेद निश्चय बालकेन अधिगतम्। द्वितीयम् अभेद आलोचनाद्यात्मना शिरोमया गुरुणा यद्वा आचार्येण प्रबोधितः भो त्वं शिव एव तत्पर्या अवलोचयामः तावत् अहं कथं शिवः कथम् अहं तु कर्ता भोक्ता संसारी अणुः जीवः शिवः तु विपरीतस्वभाववान् अहं शिवः कथं भवितुमर्हति तद् आलोचना अभेदस्य आलोचना भवति दिक्चरीत्वम् स्वाङ्गकल्पना कल्पाद्वयप्रधासार प्रमेयात्मना भूचरीत्वेन यत् तत्र अंगांगे भावः अद्वय भवत् स्वाङ्गकल्पना अद्वयप्रधा प्रसारः अहमेव स्वयं अहमेव इदं सर्वम् इत्यादि आकार ममैव अयं विभवः इत्येवं परिजानता। तो अस्मिन् दशायां भवति प्रथा प्रमेयात्मना भूचरीत्वम् पतिहृदय विकासिना स्फुरद विखेचर्यादि शक्ति चतुष्टयं सांशं शिवतत्त्वात् बहिर्भूतम्। तत्र शिवतत्त्वे यद्यपि अर्धविकल्पं यद्वा एकस्मिंश्चित् आलेख्य विशेषे किं भवति गजवृषभयोराकृतिवत् अस्मिन्नेव शिव एकस्मिन्नेव वस्तुनि शिवशक्तिभेदविभागकल्पनां कुर्मः। तो इदानीं वागात्मना यद्वा इच्छा ज्ञान क्रियात्मना प्रसृता स्वातंत्र्यशक्तिः किंचित पार्थक्यम् आमृशति तदानीं शिवतत्त्वात् बहिर्भूतं यदानीं सर्वापि संगृह्यन्ते शिवे समाविश्यन्ते तदानीं भवति केजर्यादिषु न तदानीं भवति शिवतत्त्वात् अबहिर्भावः
तत्तु न वाग्व्यवहारगोचरः तत्र वाचां तत्र गतिरेव नास्ति गोचरीभूत भूतम् इति आगमसम्प्रदाये सिद्धमर्थं मातु अहमर्थविषये अहमर्थे तु सर्वापि वाक् तस्मिन् अकार हकारयोरन्तर्वर्ती एव वर्तते सर्वं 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 सर्वा वाक् तत्र किं भवति पर्यवसीयते अहमर्थे पर्यवसीयते तो तत्र वचो हि तस्य निरूपणं न सम्भवति तत् यदानीं भगवती चित्शक्त्यात्मिका भगवती स्वयं स्वात्मानं ज्ञापयति आविष्करोति भक्तं प्रति तेनैव एवं ज्ञातुं शक्यते अतएव भगवत्याः पुरतः इत्येव प्रार्थ्यते वेदिके वर्तते वेदे वाङ् मनसि प्रतिष्ठिता मनो मे वाचि प्रतिष्ठितमाविराविर्मयेधि वेदस्य माणि स्तः श्रुतं वेमा प्रहासीरनेनाधीते नहोरात्रां सन्दधामिरतं पतिष्यामि सत्यं वदे वाङ्मये मनसि प्रतिष्ठिता मनो मे वाचि प्रतिष्ठिता यदानीं वाङ् मनसि प्रतिष्ठति वाची इन्द्रियाणि मनसि प्रतिष्ठिता श्रीमद्भागवते सप्तमेऽध्याये प्रह्लादे तत्र ध्यानावस्थायां वाचि वैकारिकं मनः वाचं वर्णसमाम्नाये वाचि वैकारिकं मनः वाचि वैकारिकं मनः वाचि समावेश्य वाचं वर्णसमाम्नाये तमोङ्कारे स्वरे न्यसेत् ओङ्कारं बिन्दौ नादेतु तं तु प्राणे महत्यमुं विश्वस्य तैजस प्राज्ञा तुरीय आत्मा समन्वयात् आत्मयाजी उपशांतात्मा आत्मस्थो न निवर्तते श्रीमद् भागवते वैयासिक्य लय प्रक्रिया वर्तते वैयासिक्य लय प्रक्रिया शंकर भगवत पूज्य पादानाम् अपि पूर्ववर्तिनी प्रक्रिया वर्तते अस्याः अनुसरतारः अपि बहवः सिद्धाः भवन्ति तत्र लय प्रक्रियायामपि वाचां वर्णसमाम्नाये सम्पूर्णं वाक् वर्णसमाम्नाये वाचां वर्णसमाम्नाये वाचि वैकारिकं मनः सम्पूर्णं मनस्तत्त्वं वाचं वर्णसमाम्नाये वाचं वर्णसमाम्नाये तमोङ्कारे स्वरे ओङ्कारे स्वरे सम्पूर्णं मातृकाक्षराणाम् ओङ्कारे समावेशः क्रियते ओंकारस्य नादे नादस्य बिंदु इत्यस्य प्राणे तं तु प्राणे महत्यमुं विश्वस्य तेजस प्राज्ञा तुरीय आत्मा समन्वयात् आत्मयाजुपशान्तात्मा आत्मस्थो निवर्तते इति अस्मिन् लय प्रक्रियायामपि किं भवति अस्य श्रम परिहारमेपि प्राप्नोसि हे मच्छये जातं पंचवृत्तितनुरम्ब निर्गता शक्तिरर्पित कुलप्रभासना त्वं शिवादकुलतः सभेयुषि तेन तत्र पुनरेषि विश्रमम् तत्र भगवत्याः पुनः तत्र पंचवृत्तिः और शक्तेः कुलस्य प्रभासनं तत्सर्वम् अद्य श्वः अध्येष्यामः ओम नमो हम पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानंद रूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विदायिने चिदानंद घन स्वात्म परमार्थावभासि